श्रीललितांबिकाये नमः जय देवी जगन्मातर जय देवी परात्परे जय कल्याण निलये जय कामकलात्मिके जय कामेश वामाक्षी जय कामाक्षी सुंदरी जय अखिल जय कामेशी कामदे जय दिवी ब्रह्मनंदरसात्कारायणी पर नशेष्टपे जय श्रीकंठदे जय श्री श्रीलिताबिके जय श्री विजये देवी विजय श्री समृद्धि दे जातस्य जायमानस्य चेष्टापूर्तस्य हेतवे नमस्तस्यै त्रिजगतां पालयित्र्यै नमो नमः कलामुहूर्तकाष्ठा संवत्सरात्मने नमः सहस्रशीर्षायै सहस्रमुखलोचने नमसहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे देवी महतोऽपि महीयसी परात्परतरे मातस्तेजस्त्वं तेजसामपि अतलं तु भवेत् पादौ वितलं जानुनीतव। प्रसातलं कटीदेशः। कटिदेशः कुक्षिस्ते धरणी भवेत् हृदयं तु भुवर्लोकः स्वस्ते मुखमुदाहृतम् ऋषश्चन्द्रार्कदहना दिशस्ते बाहवोऽम्बिके मरुतस्ते तनूज्वासा वाचस्ते श्रुतयोखिलाः क्रीडा ते लोकरचना सखा ते चिन्मयः शिवः आहारस्ते सदानन्दो वासस्ते हृदयं सतां दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहानभस्ते तु तारकाः कुसुमानि ते धर्माद्या स्युरधर्माद्यायुधानि ते यमाश्च नियमाश्चैव परपादरुहास्तथा स्तनौ स्वाहा स्वधाकारौ लोकोज्जीवनकारकौ प्राणायामस्तु ते नासा सरस्वती प्रत्याहारस्त्विन्द्रियाणि ध्यानं ते धीस्तृडासनं मनस्ते धारणा ते समाधिका महीरुहास्ते गरुहाः प्रभातं वसनं तव भूतं भव्यं भविष्यच्च नित्यं च तव विग्रहम् यज्ञरूपा जगद्धात्री विश्वग्रूपा च पावनी आधारं त्वां प्रपश्यन्ति न सम्यग् निखिलां प्रजाः हृदयस्थापि लोकानां अदृश्य मोहनात्मिका नामरूपविभागं च या करोति स्वली तिष्ठन्ति तेष्वसक्ता च कामदा नमस्तस्यै महादेव्यै सर्वशक्त्यै नमो नमः या देवी परमाशक्तिः परब्रह्माभिदायिनी ब्रह्मानन्दाभिधानायै तस्यै देव्यै नमो नमः यदाज्ञया प्रवर्तन्ते वह्नि सूर्येन्दुमारुताः पृथिव्यादीनि भूतानि तस्यै देव्यै नमो नमः या ससर्जविधातारं सर्गादावादि भूरियं दधार स्वयमेवैका तस्य रणी ययाकाशाद्यमेयया यस्यामुदेति सविता तस्यै देव्यै नमो नमः यदन्तरस्थं त्रिदिवं यदाधारोऽन्तरिक्षकः यन्मयश्चाखिलो लोकस्तस्यै देव्यै नमो नमः यत्रोदेति जगत्कृत्स्नं यत्र तिष्ठति निर्भरं यत्रान्तमेति काले तु तस्यै देव्यै नमो नमः नमो नमस्ते रजसोभवायै नमो नमः सात्विकसंस्थितायै नमो नमस्ते तमसोहरा जगदेकमात्रे नमो नमस्ते जगदेकपित्रे नमो नमस्ते किल तन्त्ररूपे नमो नमस्ते किल यज्ञरूपे नमो नमो लोकगुरुप्रधाने नमो नमस्ते किल वाग्विभूत्यै नमोऽस्तु लक्ष्म्यै जगदेकतुष्ट्यै नमो नम शाम्भवि सर्वशक्त्यै अनादिमध्यान्तमपाञ्च भौतिकं ह्यपां अरूपमद्वन्द्वमदृष्टिगोचरं प्रभावमर्घ्यं कथमम्बवर्ण्यते प्रसीदविश्वेश्वरि विश्ववन्दिते प्रसीदविश्वेश्वरि वेदरूपिणी प्रसीद, प्रसीद, प्रसीद मायामयि मन्त्रविग्रहे